अथ अष्टसप्ततितमोऽध्यायः। श्रीशुक उवाच, शिशुपालस्य शाल्वस्य पौण्ड्रकस्यापि दुर्मतिः परलोकगतानां च कुर्वन् पारोक्षसौहृदम्। एकः पदातिः संक्रुद्धो गदापाणिः प्रकम्पयन्, पद्भ्यामिमां महाराज महासत्त्वो व्यदृश्यत। तन्तथा यान्तमालोक्य गदामादाय सत्वरः, अवप्लुत्यरथात् कृष्णः सिन्धुं वेलेव प्रत्यधात्। गदामुद्यम्य कारुषो मुकुन्दं प्राह दुर्मदः, दिष्ट्या दिष्ट्या भवानद्या मम दृष्टिपथं गतः। त्वं मातुलेयो नः कृष्ण मित्रध्रुं मां जिघांससि, अतस्त्वां गदया मन्द हनिष्ये वज्रकल्पया। तर्ह्यानृण्यम् उपैम्यज्ञ मित्राणां मित्रवत्सलः, बन्धुरूपमरिं हत्वा व्याधिं देहचरं यथा। एवं रोक्षैस्तु धन्वाक्यैः कृष्णं तोत्रैरिव द्विपं गदया ताडयन्मूर्ध्नि सिंहवद् व्यनदच्च सः। गदयाभिहतोऽप्याजौ न चचालयदुद्वहः, कृष्णोऽपि तमहन् गुर्व्या कौमोदक्यास्तनान्तरे। गदा निर्भिन्न हृदय उद्वमन् रुधिरं मुखात्, प्रसार्य केशबाहुं घ्रीन् धरण्यां न्यपदद्व्यसुः। ततः सूक्ष्मतरं ज्योतिः कृष्णमाविशदद्भुतं, पश्यतां सर्वभूतानां यथा चैद्यवधे नृप। विदूरथस्तु तद्भ्राता भ्रातृशोकपरिप्लुतः, आगच्छतसि चर्मभ्याम् उच्छ्वसंस्तज्जिघांसया। तस्य चापततः कृष्णः चक्रेण क्षुरनेमिना शिरोजहार राजेन्द्र, सकिरीडं सकुण्डलम्। एवं सौभं च साल्वं च दन्तवक्त्रं सहानुजं, हत्वा दुर्विषहानन्यैः ईडितः सुरमानवैः। मुनिभिः सिद्धगन्धर्वैर्विद्याधरमहोरगैः, अप्सरोभिः पितृगणैः यक्षैः किन्नरचारणैः। उपगीयमानविजयः कुसुमैरभिवर्षितः, व्रतश्च वृष्णिप्रवरैः विवेशालङ्कृतां पुरीम्। एवं योगेश्वरः कृष्णो भगवान् जगदीश्वरः, ईयते पशुदृष्टीनां निर्जितो जयतीति सः। श्रुत्वा युद्धोद्यमं रामः कुरूणां सह पाण्डवैः, तीर्थाभिषेकव्याजेन मध्यस्थः प्रययौ किल। स्नात्वा प्रभासे सन्दर्प्या देवर्षिपितृमानवान्, सरस्वतीं प्रतिस्रोतं ययौ ब्राह्मणसंवृतः। पृथूदकं बिन्दुसरस्त्रितकूपं सुदर्शनं, विशालं ब्रह्मतीर्थं च चक्रं प्राचीं सरस्वतीं। यमुनामनुयान्येव गङ्गामनुच भारत, जगामनैमिषं यत्र ऋषयः सत्रमासते। तमागतमभिप्रेत्य मुनयो दीर्घसत्रिणः, अभिनन्द्य यथान्यायं प्रणम्योत्थाय चार्चयन्। सोऽर्चितः सपरिवारः कृतासनपरिग्रहः, रोमहर्षणमासीनं महर्षेः शिष्यमैक्षत। अप्रत्युत्थायिनं सूतमकृतप्रह्वणाञ्जलिम्, अध्यासीनं च तान् विप्रांश्चुकोपोद्वीक्ष्य माधवः। कस्मादसाविमान् विप्रानध्यास्ते प्रतिलोमजः, धर्मपालांस्तथैवास्मान् वधमर्हति दुर्मतिः। ऋषेर्भगवतो भूत्वा शिष्योऽधीत्य बहूनि च, सेतिहासपुराणानि धर्मशास्त्राणि सर्वशः। अदान्तस्याविनीतस्य वृथा पण्डितमानिनः, न गुणाय भवन्ति स्म नटस्येवाजितात्मनः। एतदर्थो हि लोकेऽस्मिन्नवतारो मया कृतः, वध्यामे धर्मध्वजिनः ते हि पातकिनोऽधिकाः। एतावदुक्त्वा भगवान् निवृत्तोऽसद्वधादपि, भावित्वा तं कुशाग्रेण करस्थेनाहनत् प्रभुः। हा हेति वादिनः सर्वे मुनयः खिन्नमानसाः, ऊचुः सङ्कर्षणं देवम् अधर्मस्ते कृतः प्रभो। अस्य ब्रह्मासनं दत्तमस्माभिर्यदुनन्दन, आयुश्चात्माक्लमं तावद् यावत्सत्रं समाप्यते। अजानतैवाचरितः त्वया ब्रह्मवधो यथा, योगेश्वरस्य भवतो नाम्नायोऽपि नियामकः। यद्येतद्ब्रह्महत्यायाः पावनं लोकपावना,
चरिष्यति भवाम लोक संग्रहो अनन्यचोदितः। श्री भगवानुवाच करिष्ये वधनिर्वेशं लोकानुग्रहकाम्यया नियमः प्रथमे कल्पे यावान् सतु विधीयतां दीर्घमायुर्बतैतस्य सत्त्वमिन्द्रियमेव च आशासितं यत्तद्ब्रूत साधये योगमायया। ऋषय ऊचुः अस्त्रस्य तव वीर्यस्य मृत्योरस्माकमेव च यथा भवेद्वचः सत्यं तथा राम विधीयताम्। श्रीभगवानुवाच आत्मा वै पुत्र उत्पन्न इति वेदानुशासनं तस्मादस्य भवेद्वक्ता आयुरिन्द्रियसत्त्ववान् किं वः कामो मुनिश्रेष्ठा ब्रूताहं करवाण्यथ अजानतः त्वपचितिं यथा मे चिन्त्यतां बुधाः। ऋषय ऊचुः इल्वलस्य सुतो घोरो बल्वलो नाम दानवः सदूषयति नः सत्रम् एत्य पर्वणि पर्वणि तं पापं जहिदाशार्ह तन्नः शुश्रूषणं परं पूयशोणितविण्मूत्रसुरमांसाभिवर्षिणं ततश्च भारतं वर्षं परीत्य सुसमाहितः चरित्वा द्वादशमासांस्त्यर्थस्नायी विशुध्यसे। श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे दशमस्कन्धे उत्तरार्धे बलदेवचरित्रे बल्वलवधोपक्रमो नामाष्टसप्ततितमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।